श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 370तमः सर्गः। दर्शयित्वा तु रामाय सीतायाः परिमार्गणे वाक्यमन्वर्थमर्थज्ञः कबन्धः पुनरब्रवीत्। येष रामशिवः पन्थाः यत्रैते पुष्पिता द्रुमाः प्रतीचीं दिशमाश्रित्य प्रकाशन्ते मनोरमाः। जम्बूप्रियाळपनस प्लक्षन्यग्रोधसिन्धुकाः अश्वत्थाः कर्णिकाराश्च चूताश्चान्ये च पादपाः। धन्वना नागवृक्षाश्च तिलकानक्तमालकाः नीलाशोकाः कदम्बाश्च करवीराश्च पुष्पिताः। अग्निमुख्या अशोकाश्च सुरक्ताः पारिभद्रकाः तानारुह्याथवा भूमौ पातयित्वा च तान् बलात् फलान्यमृतकल्पानि भक्षयन्तौ गमिष्यथः। तदतिक्रम्य काकुत्स्था वनं पुष्पितपादपम् नन्दनप्रतिमं चान्यत् कुरवो ह्युत्तरा इव। सर्वकालफला यत्र पादपा मधुरश्रवाः सर्वे च ऋतवस्तत्र वने चैत्ररथे यथा। फलभारानतास्तत्र महाविटपधारिणः शोभन्ते सर्वतस्तत्र मेघपर्वतसन्निभाः। तानारुह्याथवा भूमौ पातयित्वा यथा सुखम् फलान्यमृतकल्पानि लक्ष्मणस्ते प्रदास्यति। चङ्क्रमाणौ वरान् देशान् शैलाच्छैलं वनाद्वनम् ततः पुष्करिणीं वीरौ पम्पां नाम गमिष्यथः। अशर्करामविभ्रंशां समतीर्थामशैवलां रामसञ्जातवालाकां कमलोत्पलशालिनीम्। तत्र हंसाः प्लवाः क्रौञ्चाः कुरराश्चैव राघवा वल्गुस्वना विकूजन्ति पम्पासलिलगोचराः। नोद्विजन्ते नरान् दृष्ट्वा वधस्या कोविदाः शुभाः घृतपिण्डोपमान् स्थूलान् तान् द्विजान् भक्षयिष्यथः। रोहितान् वक्रतुण्डांश्च नडमीनांश्च राघवा पम्पायाम् इषुभिः मत्स्यान् तत्र रामवरान् हतान्। निस्त्वक्पक्षानयस्तप्तान् अकृशानेककण्टकान् तव भक्त्या समायुक्तः लक्ष्मणः सम्प्रदास्यति।
भृशन्ते खादतो मत्स्यान् पम्पायाः पुष्पसञ्चये पद्मगन्धिशिवं वारि सुखसीतमनामयम् उद्धृत्य सतताक्लिष्टं रौप्यस्फाटिकसन्निभम् असौ पुष्करपर्णेन लक्ष्मणः पाययिष्यति स्थूलान् गिरिगुहाशय्यान् वराहान् वनचारिणः अपां लोभादुपावृत्तान् वृषभानिव नर्दतः रूपान्वितांश्च पम्पायां द्रक्ष्यसि त्वं नरोत्तमा सायाह्ने विचरन् राम विटपीन्माल्यधारिणः शीतोदकं च पम्पायाः दृष्ट्वा शोकं विहास्यसि सुमनोभिश्चितांस्तत्र तिलकान्नक्तमालकान् उत्पलानि च फुल्लानि पङ्कजानि च राघव नतानि कश्चिन्माल्यानि तत्रारोपयिता नरः न च वै म्लानतां यान्ति न च शीर्यन्ति राघव मतङ्गशिष्यास्तत्रासन् ऋषयः सुसमाहिताः तेषां भाराभितप्तानां वन्यमाहरतां गुरोः ये प्रपेतुर्महीं तूर्णं शरीरात् स्वेदबिन्दवः तानि जातानि माल्यानि मुनीनां तपसा तदा स्वेदबिन्दुसमुत्थानि न विनश्यन्ति राघव तेषां गतानामद्यापि दृश्यते परिचारिणी श्रमणी शबरी नाम काकुत्स्थ चिरजीविनी त्वां तु धर्मे स्थिता नित्यं सर्वभूतनमस्कृतं दृष्ट्वा देवोपमं राम स्वर्गलोकं गमिष्यति ततस्तद्रामपम्पायाः तीरमासाद्य पश्चिमम् आश्रमस्थानमतुलं गुह्यं काकुत्स्थ पश्यसि न तत्राक्रमितुं नागाः शक्नुवन्ति तमाश्रमम् विविधास्तत्र वै नागाः वने तस्मिंश्च पर्वते ऋषेस्तस्य मतङ्गस्य विधानात्तच्च काननम् तस्मिन्नन्दनसङ्काशे देवारण्योपमे वने नानाविहगसङ्कीर्णे रंस्यसे रामनिर्वृतः ऋष्यमूकश्च पम्पायाः पुरस्तात्पुष्पितद्रुमः सुदुःखारोहणो नाम शिशुनागाभिरक्षितः उदारो ब्रह्मणा चैव पूर्वकाले विनिर्मितः शयानः पुरुषो राम तस्य शैलस्य मूर्धनि यत्स्वप्ने लभते वित्तं तत्प्रबुद्धोऽधिगच्छति
न त्वेनं विषमाचारः पापकर्माधिरोहति यस्तु तं विषमाचारः पापकर्माधिरोहति तत्रैव प्रहरन्त्येनं सुप्तमादाय राक्षसाः तत्रापि शिशुनागानाम् आक्रन्दः श्रूयते महान् क्रीडतां रामपम्पायां मतङ्गारण्यवासिनाम् सिक्तारुधिरधाराभिः संहृत्य परमद्विपाः प्रचरन्ति पृथक्कीर्णाः मेघवर्णास्तरस्विनः ते तत्र पीत्वा पानीयं विमलं शीतमव्ययम् निर्वृताः संविगाहन्ते वनानि वनगोचराः वृक्षांश्च द्वीपिनश्चैव नीलकोमलकप्रभान् रुरूनपेतापजयान् दृष्ट्वा शोकं जयिष्यसि राम तस्य तु शैलस्य महती शोभते गुहा शिलापिधाना काकुत्स्था दुःखं चास्याः प्रवेशनम् तस्या गुहायाः प्राग्द्वारे महान् शीतोदको ह्रदः फलमूलान्वितो रम्यः नानामृगसमावृतः तस्यां वसति सुग्रीवः चतुर्भिः सह वानरैः कदाचित् शिखरे तस्य पर्वतस्यावतिष्ठते कबन्धस्त्वनुशास्यैवं तावुभौ रामलक्ष्मणौ स्रग्वी भास्करवर्णाभः खे व्यरोचत वीर्यवान् तं तु खस्थं महाभागं कबन्धं रामलक्ष्मणौ प्रस्थितौ त्वं व्रजस्वेति वाक्यमूचतुरन्तिके गम्यतां कार्यसिद्ध्यर्थम् इति तावब्रवीत् स च सुव्रतौ तावनुज्ञाप्य कबन्धः प्रस्थितस्तदा स तत्कबन्धः प्रतिपद्य रूपम् वृतः श्रिया भास्करतुल्यदेहः निदर्शयन् राममवेक्ष्य खस्थः सख्यं कुरुष्वेति तदाभ्युवाच इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 370तमः सर्गः।